हरिः ओम्। प्रथमः स्कन्दः एकादशतमोऽध्यायः तृतीयः श्लोकः। तमुपसृत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः परमात्मनः अधरोष्ठे यः स्थितः उत्तमः दवलोदरोदरः शोणशोणिमा लालिमा सम्पन्नः यथा अब्जखण्डे कलहंशः इव उत्स्वनः रवमानः गुञ्जायमानः किञ्चित् गानं कुर्वन् एषः यदा जनैः श्रुतः यदा प्रजाभिः श्रुतः तमुपसृत्य निनदं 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 आ तथा तु तद्निनदं ध्वनिः जगद्भयभयावहं संसारस्य कृते अर्थात् संसारे स्थिताः ये राक्षसाः असुराः यानि च असत्तत्वानि तेषां कृते भयङ्करः एषः ध्वनिः। एषः शङ्खध्वनिः भयङ्करः जगद्भयभयावहं। किन्तु प्रजायाः कृते तु बहु आनन्ददः बह्वानन्ददः एषः। सर्वेषाम् अन्तःकरणे सर्वासां प्रजानाम् अन्तःकरणे ओ महान् उत्सवः अद्य वयं सनातनः। ओ एषः पाञ्चजन्यस्य एव ध्वनिः। अतः श्रुत्वा सर्वेपि प्रहर्षितमनस्काः सर्वेषाम् अन्तःकरणे अस्माकं नाथः समायातः अस्माकं प्रजावत्सलः राजा समायातः अस्माकं भगवान् समायातः अस्माकं सर्वेश्वरः समायातः अस्माकं आत्मा समायातः अस्माकं जीवनः समायातः अस्माकं सर्वस्वं समायातः इति प्रजानाम् अन्तःकरणे यः भावः। अतः सर्वेपि भर्तृदर्शनलालसाः अथवा सर्वाः अपि भर्तृदर्शनलालसाः सर्वाः प्रजाः उत वा सर्वे जनाः प्रत्युद्ययुः आगताः दर्शनार्थं। तो सर्वेपि स्वगृहात् बहिर्निर्गताः यत्र कृषिप्रदेशेषु स्थिताः सर्वेपि नगरं प्रति धावन्तः सर्वेपि सोत्साहेन एषः ध्वनिः अस्मत् परमात्मनः इति कृत्वा परमात्मनः दर्शनार्थं लालायिताः इति बहु उत्तमः एषः उपक्रमः खलु। यत् परमात्मना शङ्खध्वनिः कृतः सर्वेषाम् अन्तःकरणे आनन्दस्सञ्जातः। ओ जगद्भयभयावहम् अर्थात् जगत् के असत्व सत्वों को बड़ा ही भय प्रदान करने वाला ऐसा यह पांचजन्य शंख और उस पांचजन्य शंख का भगवान के अधरामृत से निकली हुई हवा से जो शंख का ध्वनि यह शंख का ध्वनि असत सत्वों को तो बड़ा ही भय देता था लेकिन प्रजा के भीतर बड़ा ही संतोष देता था। आज हमारे नाथ आ गए आज हमारे गिरिवर आ गए आज हमारे भगवान आ गए आज हमारे सर्वेश्वर आ गए आज हमारे द्वारिका के नाथ आ गए बड़ो आनंद जा हो रहे हो हे आज भगवान स्वयं
हमारे यहाँ आ गए, आज हम सनाथ हो गए हैं, और इसीलिए इसको सुनते ही, इस ध्वनि को सुनते ही बड़े ही आनंद में आकर के भरदुर्दर्शन लाल साहा सबके सब नगर की ओर दौड़ रहे हैं। नगर की बाहर जिधर आवाज़ ये शंख ध्वनि हुई, उधर दौड़ते हुए भगवान के दर्शन के लिए आ रहे हैं। परमात्मा क्या, परमात्मा के श्री चरणों में हम भी बारंबार प्रणाम करते हैं। हरि ही शरणम हरि शरणम हरि शरणम मम हरि शरणम हरि शरणम मम हरि शरणम हरि शरणम मम हरि शरणम।